प्रियमित्राणि नमस्कारः। अष्टमवर्गस्य रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं 12पाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति कः रक्षति कः रक्षितः इति। अधुना पाठपरिचयं पश्यामः। प्रस्तुतः पाठः पर्यावरणरक्षणसन्दर्भे अस्ति। मित्राणि, आधुनिककाले अस्माकं समाजे प्लास्टिक् इत्यस्य सर्वत्र उपयोगः दृश्यते। प्लास्टिक् इत्यस्य प्रयोगः पर्यावरणार्थं घातकः अस्ति। अतः प्लास्टिक् इत्यस्य दुष्परिणामान् ज्ञात्वा प्रदूषणस्य नियन्त्रणं कथं करणीयम् इति विषयः अस्मिन् पाठे चर्चितः अस्ति। यः पर्यावरणं रक्षति सः एव रक्षितः भवति इति पाठस्य आशयः वर्तते। एवं पाठस्य प्रथमे भागे अस्माभिः वाचनं श्रुतम्। अधुना पाठस्य विवरणं पश्यामः। आदौ प्रथमं वाक्यं पश्यन्तु। काश्चन बालिकाः भ्रमणाय निर्गताः परस्परमालपन्ति। आदौ अस्य वाक्यस्य शब्दार्थान् पश्यामः। काश्चन इत्यत्र काः चन इति विच्छेदः अस्ति। काश्चित् इत्यर्थः। काः इत्यत्र किम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः बहुवचनम् अस्ति। बालिकाः इत्यत्र बालिका इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनरूपम् अस्ति। कन्याः इत्यर्थः। भ्रमणाय इत्यत्र भ्रमण इति अकारान्तपुल्लिङ्गशब्दः चतुर्थी विभक्तिः एकवचनम् अस्ति। अटनाय अथवा भ्रमणार्थम् इत्यर्थः। निर्गताः इत्यत्र निर् उपसर्गः गम् धातुः क्त प्रत्ययः अस्ति। निर्गता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् बहिर्गताः। परस्परम् इति विशेषणपदम् अस्ति। आलपन्ति इति आङ् उपसर्गः लप् धातुः लट्लकारः प्रथमपुरुषः बहुवचनरूपम् अस्ति, अर्थात् सम्भाषणं कुर्वन्ति। अधुना भावम् अवगच्छामः। निर्गताः अर्थात् बहिर्गताः। काः निर्गताः? काश्चन बालिकाः निर्गताः। काश्चन बालिकाः किमर्थं निर्गताः? काश्चन बालिकाः भ्रमणाय निर्गताः। भ्रमणाय निर्गताः बालिकाः किं कुर्वन्ति? भ्रमणाय निर्गताः बालिकाः आलपन्ति। भ्रमणाय निर्गताः बालिकाः कथम् आलपन्ति? भ्रमणाय निर्गताः बालिकाः परस्परम् आलपन्ति। अधुना अग्रिमं भागं पठामः। रिपञ्ची वदति, परमिन्दर् परमिन्दर्, एहि आगच्छ, उपवनं प्रविशामः। परमिन्दर्, अरे, उपवनस्य द्वारे एव प्लास्टिक् स्यूतकानि क्षिप्तानि, इतस्ततः विकीर्णानि। इदानीं वाक्ययोः शब्दार्थान् पश्यन्तु। एहि इत्यत्र आ उपसर्गः इण् धातुः लोट्लकारः मध्यमपुरुषः एकवचनम् अस्ति।
आगच्छ इत्यर्थः। आगच्छ इत्यत्र आ उपसर्गः, गम् धातुः, लोट्लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। आयाहि इत्यर्थः। उपवनम् इत्यस्मिन् पदे उपवन इति अकारान्तनपुंसकलिङ्गशब्दः, द्वितीया विभक्तिः, एकवचनम् अस्ति। उद्यानम् इत्यर्थः। प्रविशामः इत्यत्र प्र उपसर्गः, विशुधातुः, लट्लकारः, उत्तमपुरुषः, बहुवचनम् अस्ति। प्रवेशं कुर्मः इत्यर्थः। उपवनस्य इत्यत्र उपवन इति अकारान्तनपुंसकलिङ्गशब्दः, षष्ठी विभक्तिः, एकवचनं वर्तते। उद्यानस्य इत्यर्थः। द्वारे इत्यत्र द्वार इति अकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति। अर्थात् प्रवेशमार्गे। एव इति अव्ययपदं निश्चयेन इत्यर्थं बोधयति। प्लास्टिकस्यूतकानि इत्यत्र प्लास्टिकस्यूतक इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनम् अस्ति। प्लास्टिकपुटकानि इत्यर्थः। प्लास्टिक की थैलियाँ इति हिन्द्यर्थः। क्षिप्तानि इत्यत्र क्षिप् धातुः, क्त प्रत्ययः, क्षिप्त इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनम् अस्ति। अर्थात् प्रक्षेपणं कृतानि। इतस्ततः इत्यत्र इतः ततः इति विच्छेदः। एतत् अव्ययपदम् अत्र तत्र इत्यर्थं बोधयति। विकीर्णानि इत्यत्र विकीर्ण इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनम् अस्ति। अर्थात् प्रसरितानि। फैली हुई इति हिन्द्यर्थः। इदानीं प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। प्रविशामः अर्थात् प्रवेशं कुर्मः। काः प्रविशन्ति? बालिकाः प्रविशन्ति। बालिकाः कुत्र प्रविशन्ति? बालिकाः उपवनं प्रविशन्ति। क्षिप्तानि अर्थात् प्रक्षेपणं कृतानि। कानि क्षिप्तानि सन्ति? प्लास्टिक् स्यूतकानि क्षिप्तानि सन्ति। प्लास्टिक् स्यूतकानि कुत्र क्षिप्तानि सन्ति? प्लास्टिक् स्यूतकानि द्वारे क्षिप्तानि सन्ति। प्लास्टिक् स्यूतकानि कस्य द्वारे क्षिप्तानि विकीर्णानि च सन्ति? प्लास्टिक् स्यूतकानि उपवनस्य द्वारे क्षिप्तानि विकीर्णानि च सन्ति। प्लास्टिक् स्यूतकानि उपवनस्य द्वारे क्षिप्तानि कुत्र च विकीर्णानि सन्ति? प्लास्टिक् स्यूतकानि उपवनस्य द्वारे क्षिप्तानि, इतस्ततः च विकीर्णानि सन्ति। अधुना अग्रिमं वाक्यं पठामः। कचनार् वदति। जनाः प्रमादं कुर्वन्ति। प्लास्टिक् पुटकेषु खाद्यवस्तूनि गृहीत्वा भक्षयन्ति। परं तानि पुटकानि मार्गे यत्र कुत्रापि क्षिपन्ति। इदानीम् अस्य वाक्यस्य शब्दार्थान् पश्यामः। जनाः इत्यत्र जन इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, बहुवचनं वर्तते। व्यक्तयः अथवा मनुष्याः इत्यर्थः। प्रमादम् इत्यत्र प्रमाद इति अकारान्तपुल्लिङ्गशब्दः, द्वितीया विभक्तिः, एकवचनम् अस्ति। इत्युक्ते अपराधम्।
कुर्वन्ति इत्यत्र कृ धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् आचरन्ति। प्लास्टिक् पुटकेषु इत्यत्र प्लास्टिक् पुटक इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः बहुवचनम् अस्ति। प्लास्टिक् स्यूतेषु इत्यर्थः। खाद्यवस्तूनि इत्यत्र खाद्यवस्तु इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति। भोज्यपदार्थाः इत्यर्थः। गृहीत्वा इत्यत्र ग्रहधातुः क्त्वा प्रत्ययः अस्ति। एतद् अव्ययपदं वर्तते। स्वीकृत्य इत्यर्थः। भक्षयन्ति इत्यत्र भक्षधातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। खादन्ति इत्यर्थः। तानि इत्यत्र तद् इति दकारान्तसर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् प्लास्टिक् पुटकानि। पुटकानि इत्यत्र पुटक इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति। स्यूतकानि इत्यर्थः। मार्गे इत्यत्र मार्ग इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। पथि इत्यर्थः। यत्र कुत्रापि इत्यत्र कुत्र अपि इति विच्छेदः। पदत्रयमपि अव्ययपदं वर्तते, अर्थात् यस्मिन् कस्मिन् अपि स्थाने। क्षिपन्ति इत्यत्र क्षिप् धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। क्षेपणं कुर्वन्ति इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। कुर्वन्ति अर्थात् आचरन्ति। के कुर्वन्ति? जनाः कुर्वन्ति। जनाः किं कुर्वन्ति? जनाः प्रमादं कुर्वन्ति। भक्षयन्ति अर्थात् खादन्ति। के भक्षयन्ति? जनाः भक्षयन्ति। जनाः कथं भक्षयन्ति? जनाः गृहीत्वा भक्षयन्ति। जनाः कानि गृहीत्वा भक्षयन्ति? जनाः खाद्यवस्तूनि गृहीत्वा भक्षयन्ति। जनाः केषु खाद्यवस्तूनि गृहीत्वा भक्षयन्ति? जनाः प्लास्टिक् पुटकेषु खाद्यवस्तूनि गृहीत्वा भक्षयन्ति। क्षिपन्ति अर्थात् क्षेपणं कुर्वन्ति। के क्षिपन्ति? जनाः क्षिपन्ति। जनाः कानि क्षिपन्ति? जनाः प्लास्टिक् पुटकानि क्षिपन्ति। जनाः प्लास्टिक् पुटकानि कुत्र क्षिपन्ति? जनाः मार्गे यत्र कुत्रापि प्लास्टिक् पुटकानि क्षिपन्ति। अधुना अग्रिमं संवादं पठामः। रोजलिन् वदति, महती इयं समस्या, अपि प्रविशामः? रिपञ्ची, अस्तु प्रविशामः। सर्वाः उपवने प्रविशन्ति। कचनार्, कुत्र उपविशामः? रिपञ्ची, अस्मिन् काष्ठपीठे उपविशामः। सर्वाः प्रविशन्ति। इदानीं शब्दार्थान् पश्यामः। महती इत्यत्र महती इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। विशाला अथवा बृहती इत्यर्थः। इयम् इत्यत्र
इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। एषा इत्यर्थः। समस्या इत्यत्र समस्या इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अपि इति अव्ययपदं किम् इति भावं सूचयति। प्रविशामः इत्यत्र प्र उपसर्गः, विश् धातुः, लट्लकारः, उत्तमपुरुषः, बहुवचनम् अस्ति। प्रवेशं कुर्मः इत्यर्थः। अस्तु इत्यत्र अस् धातुः, लोट्लकारः, प्रथमपुरुषः, एकवचनम् अस्ति। भवतु इत्यर्थः। सर्वाः इत्यत्र सर्वा इति आकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः बहुवचनम् अस्ति। अर्थात् बालिकाः। प्रविशन्ति इत्यत्र प्र उपसर्गः, विश् धातुः, लट्लकारः, प्रथमपुरुषः, बहुवचनम् अस्ति। प्रवेशं कुर्वन्ति इत्यर्थः। कुत्र इति स्थानबोधकं प्रश्नार्थकम् अव्ययपदम् अस्ति। अर्थात् कस्मिन् स्थाने। उपविशामः इत्यत्र उप उपसर्गः, विश् धातुः, लट्लकारः, उत्तमपुरुषः, बहुवचनम् अस्ति। उपवेशनं कुर्मः इत्यर्थः। अस्मिन् इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् एतस्मिन्। काष्ठपीठे इत्यत्र काष्ठपीठ इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। काष्ठस्य पीठिकायाम् इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावं जानीमः। प्रविशामः अर्थात् प्रवेशं कुर्मः। अपि प्रविशामः इत्यस्य वाक्यस्य कः आशयः वर्तते? अपि प्रविशामः इत्यस्य वाक्यस्य वयं प्रवेशं कुर्मः किम् इति आशयः वर्तते। वाक्ये इयम् इति सर्वनामपदं कस्याः कृते प्रयुक्तम्? वाक्ये इयम् इति सर्वनामपदं समस्यायाः कृते प्रयुक्तम्। कीदृशी समस्या अस्ति? महती समस्या अस्ति। महती इति पदं कस्याः विशेषणम् अस्ति? महती इति पदं समस्या इत्यस्य पदस्य विशेषणम् अस्ति। प्रविशन्ति अर्थात् प्रवेशं कुर्वन्ति। काः प्रविशन्ति? सर्वाः प्रविशन्ति। वाक्ये सर्वाः इति पदं कासां कृते प्रयुक्तम्? वाक्ये सर्वाः इति पदं बालिकानां कृते प्रयुक्तम्। सर्वाः बालिकाः कुत्र प्रविशन्ति? सर्वाः बालिकाः उपवनं प्रविशन्ति। उपवनं प्रविश्य सर्वाः बालिकाः कुत्र उपविशन्ति? उपवनं प्रविश्य सर्वाः बालिकाः काष्ठपीठे उपविशन्ति। अस्मिन् इति सर्वनामपदं कस्य कृते प्रयुक्तम् अस्ति? अस्मिन् इति सर्वनामपदं काष्ठपीठस्य कृते प्रयुक्तम् अस्ति। अग्रिमं संवादं पठामः। रिपञ्ची पुनः वदति। अपि पश्यथ, वयं यत्र उपविष्टाः तत्र कानि वस्तूनि सन्ति? परमिन्दर्: आम् आम्, बहूनि वस्तूनि परितो विकीर्णानि। इदानीं
वाक्ययोः शब्दार्थान् पश्यन्तु। पश्यथ इत्यत्र दृश् धातुः लट्लकारः मध्यमपुरुषः बहुवचनम् अस्ति। अवलोकयथ इत्यर्थः। वयम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् बालिकाः। यत्रोपविष्टाः इत्यत्र यत्रोपविष्टा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। यस्मिन् स्थाने आसीनाः इत्यर्थः। तत्र इति स्थानबोधकम् अव्ययपदं तस्मिन् स्थाने इत्यर्थं बोधयति। कानि इत्यत्र किम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः बहुवचनम् अस्ति। वस्तूनि इत्यर्थः। वस्तूनि इत्यत्र वस्तु इति उकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। पदार्थाः इत्यर्थः। सन्ति इत्यत्र अस् धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। वर्तन्ते इत्यर्थः। आम् इति सम्मतिदर्शकम् अव्ययपदम् अस्ति। हा इति हिन्द्यर्थः। बहूनि इत्यत्र बहु इति उकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् अनेकानि। परितः इति अव्ययपदं सर्वतः इत्यर्थं बोधयति। विकीर्णानि इत्यत्र विकीर्ण इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। प्रसरितानि इत्यर्थः। इदानीं भावार्थं जानीमः। सन्ति अर्थात् वर्तन्ते। कानि सन्ति? वस्तूनि सन्ति। कियन्ति वस्तूनि सन्ति? बहूनि वस्तूनि सन्ति। बहूनि वस्तूनि कीदृशानि सन्ति? बहूनि वस्तूनि विकीर्णानि सन्ति। बहूनि वस्तूनि कुत्र विकीर्णानि सन्ति? बहूनि वस्तूनि परितः विकीर्णानि सन्ति। वाक्ये वयम् इति पदं कासां कृते प्रयुक्तम्? वाक्ये वयम् इति पदं बालिकानां कृते प्रयुक्तम्। इदानीम् अग्रिमं संवादं पठामः। कचनार् वदति, यथा स्यूतः, जलकूपी, कन्दुकम् इत्यादीनि। रोज्लिन्, हला आत्मानमपि पश्य। चेनम्म, आम् आम् पश्यामि एव। मम सविधे कङ्कतं, कुण्डलं, केशबन्धः, घटिपट्टिका, कङ्कणम् इत्यादीनि सर्वाणि विराजन्ते। किमसि वक्तुकामा? अधुना शब्दार्थान् पश्यन्तु। यथा इति अव्ययपदम् अस्ति। स्यूतः इत्यत्र स्यूत इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। पुटकम् इत्यर्थः। जलकूपी इत्यत्र जलकूपी इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। पानी की बोतल इति हिन्द्यर्थः। कन्दुकम् इत्यत्र कन्दुक इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। गेन्द् इति हिन्द्यर्थः। हला इति आह्वानसूचकम् अव्ययपदं हे सखी इति अर्थं बोधयति। आत्मानम् इत्यत्र आत्मन् इति
नकारान्तपुंलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति स्वकीयम् इत्यर्थः। पश्य इत्यत्र दृश् धातुः लोट्लकारः मध्यमपुरुषः एकवचनम् अस्ति अवलोकय इत्यर्थः। पश्यामि इत्यत्र दृश् धातुः लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति अवलोकयामि इत्यर्थः। मम इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति अर्थात् चेनम्मायाः सविधे इत्यत्र सविध इति अकारान्तपुंलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति इत्युक्ते समीपे। कङ्कतम् इत्यत्र कङ्कत इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् कङ्घा इति हिन्द्यर्थः। कुण्डलम् इत्यत्र कुण्डल इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति इत्युक्ते कर्णाभरणम् इत्यर्थः। झुम्के इति हिन्द्यर्थः। केशबन्धः इत्यत्र केशबन्ध इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् केशपाशः। घटिपट्टिका इत्यत्र घटिपट्टिका इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् घट्याः पट्टिका। कङ्कणम् इत्यत्र कङ्कण इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् चूडामणिः। इत्यादीनि इति विशेषणपदम् अस्ति अर्थात् एतादृशानि। सर्वाणि इत्यत्र सर्व इति अकारान्तसर्वनामशब्दः नपुंसकलिङ्गम् प्रथमा विभक्तिः बहुवचनम् अस्ति अर्थात् वस्तूनि। विराजन्ते इत्यत्र वि उपसर्गः राज धातुः आत्मनेपदम् लट्लकारः प्रथमपुरुषः बहुवचनं च वर्तते। सन्ति इत्यर्थः। वक्तुकामा इत्यत्र वक्तुकामा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति कथयितुम् इच्छति इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन भावं जानीमः। कानि वस्तूनि विकीर्णानि सन्ति? स्यूतः, जलकूपी, कन्दुकम् इत्यादीनि वस्तूनि विकीर्णानि सन्ति। हल आत्मानम् अपि पश्य इति कां प्रतिवदति? हल आत्मानम् अपि पश्य इति रोजलिन् चेनम्मां प्रतिवदति। का आत्मानं पश्यति? चेनम्मा आत्मानं पश्यति। चेनम्मायाः सविधे कानि कानि वस्तूनि विराजन्ते? चेनम्मायाः सविधे कङ्कतं, कुण्डलं, केशबन्धः, घटिपट्टिका, कङ्कणम् इत्यादीनि वस्तूनि विराजन्ते। किमसि वक्तुकामा इति का वदति? किमसि वक्तुकामा इति चेनम्मा वदति। का वक्तुकामा अस्ति? रोजलिन् वक्तुकामा अस्ति। मित्राणि, एतावता अस्माभिः 12 पाठस्य द्वितीयः भागः पठितः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।